ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। आकारान्तः स्त्रीलिङ्गः रमाशब्दः। आकारान्तः स्त्रीलिङ्गः रमाशब्दः। आकारान्तः स्त्रीलिङ्गः रमाशब्दः। प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः। रमा रमे रमाः रमा रमे रमाः रमा रमे रमाः। द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः। रमां रमे रमाः रमां रमे रमाः रमां रमे रमाः। तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः। रमया रमाभ्यां रमाभिः रमया रमाभ्यां रमाभिः रमया रमाभ्यां रमाभिः। चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः। रमायै रमाभ्यां रमाभ्यः रमायै रमाभ्यां रमाभ्यः रमायै रमाभ्यां रमाभ्यः। पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः। रमायाः रमाभ्यां रमाभ्यः रमायाः रमाभ्यां रमाभ्यः रमायाः रमाभ्यां रमाभ्यः। षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः। रमायाः रमयोः रमाणां रमायाः रमयोः रमाणां रमायाः रमयोः रमाणां। सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः। रमायां रमयोः रमासु रमायां रमयोः रमासु रमायां रमयोः रमासु। सम्बोधनप्रथमा सम्बोधनप्रथमा सम्बोधनप्रथमा। हे रमे हे रमे हे रमाः हे रमे हे रमे हे रमाः हे रमे हे रमे हे रमाः। इकारान्तः स्त्रीलिङ्गः मतिशब्दः इकारान्तः स्त्रीलिङ्गः मतिशब्दः इकारान्तः स्त्रीलिङ्गः मतिशब्दः। प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः। मतिः मति मतयः मतिः मति मतयः मतिः मति मतयः। द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः। मतिं मति मतिः मतिं मति मतिः मतिं मति मतिः। तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः। मत्या मतिभ्यां मतिभिः मत्या मतिभ्यां मतिभिः मत्या मतिभ्यां मतिभिः। चतुर्थी विभक्तिः चतुर्थी विभक्तिः
चतुर्थी विभक्तिः मतये मत्यै मतिभ्यां मतिभ्यः मतये मत्यै मतिभ्यां मतिभ्यः मतये मत्यै मतिभ्यां मतिभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः मतेः मत्याः मतिभ्यां मतिभ्यः मतेः मत्याः मतिभ्यां मतिभ्यः मतेः मत्याः मतिभ्यां मतिभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः मतेः मत्याः मत्योः मतीनां मतेः मत्याः मत्योः मतीनां मतेः मत्याः मत्योः मतीनां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः मतौ मत्यां मत्योः मतिषु मतौ मत्यां मत्योः मतिषु मतौ मत्यां मत्योः मतिषु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे मते हे मती हे मतयः हे मते हे मती हे मतयः हे मते हे मती हे मतयः ईकारान्तः स्त्रीलिङ्गः नदीशब्दः ईकारान्तः स्त्रीलिङ्गः नदीशब्दः ईकारान्तः स्त्रीलिङ्गः नदीशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः नदी नद्यौ नद्यः नदी नद्यौ नद्यः नदी नद्यौ नद्यः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः नदीं नद्यौ नदीः नदीं नद्यौ नदीः नदीं नद्यौ नदीः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः नद्या नदीभ्यां नदीभिः नद्या नदीभ्यां नदीभिः नद्या नदीभ्यां नदीभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः नद्यै नदीभ्यां नदीभ्यः नद्यै नदीभ्यां नदीभ्यः नद्यै नदीभ्यां नदीभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः नद्याः नदीभ्यां नदीभ्यः नद्याः नदीभ्यां नदीभ्यः नद्याः नदीभ्यां नदीभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः नद्याः नद्योः नदीनां नद्याः नद्योः नदीनां नद्याः नद्योः नदीनां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः नद्यां नद्योः नदीषु नद्यां नद्योः नदीषु नद्यां नद्योः नदीषु
संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे नदी हे नद्यौ हे नद्यः हे नदी हे नद्यौ हे नद्यः हे नदी हे नद्यौ हे नद्यः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः धेनुः धेनु धेनवः धेनुः धेनु धेनवः धेनुः धेनु धेनवः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः धेनुं धेनु धेनुः धेनुं धेनु धेनुः धेनुं धेनु धेनुः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः धेन्वा धेनुभ्यां धेनुभिः धेन्वा धेनुभ्यां धेनुभिः धेन्वा धेनुभ्यां धेनुभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः धेन्वाः धेनोः धेन्वोः धेनूनां धेन्वाः धेनोः धेन्वोः धेनूनां धेन्वाः धेनोः धेन्वोः धेनूनां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः धेनौ धेन्वां धेन्वोः धेनुषु धेनौ धेन्वां धेन्वोः धेनुषु धेनौ धेन्वां धेन्वोः धेनुषु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे धेनो हे धेनु हे धेनवः हे धेनु हे धेनु हे धेनवः हे धेनु हे धेनु हे धेनवः ऊकारान्तः स्त्रीलिङ्गः वधूशब्दः ऊकारान्तः स्त्रीलिङ्गः वधूशब्दः ऊकारान्तः स्त्रीलिङ्गः वधूशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः वधूः वध्वौ वध्वः वधूः वध्वौ वध्वः वधूः वध्वौ वध्वः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः वधूं वध्वौ वधूः
वधूं वध्वौ वधूः वधूं वध्वौ वधूः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः वध्वा वधूभ्यां वधूभिः वध्वा वधूभ्यां वधूभिः वध्वा वधूभ्यां वधूभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः वध्वै वधूभ्यां वधूभ्यः वध्वै वधूभ्यां वधूभ्यः वध्वै वधूभ्यां वधूभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः वध्वाः वधूभ्यां वधूभ्यः वध्वाः वधूभ्यां वधूभ्यः वध्वाः वधूभ्यां वधूभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः वध्वाः वध्वोः वधूनां वध्वाः वध्वोः वधूनां वध्वाः वध्वोः वधूनां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः वध्वां वध्वोः वधूषु वध्वां वध्वोः वधूषु वध्वां वध्वोः वधूषु संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे वधू हे वध्वौ हे वध्वः हे वधू हे वध्वौ हे वध्वः हे वधू हे वध्वौ हे वध्वः ऋकारान्तः स्त्रीलिङ्गः स्वसृशब्दः ऋकारान्तः स्त्रीलिङ्गः स्वसृशब्दः ऋकारान्तः स्त्रीलिङ्गः स्वसृशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः स्वसा स्वसारौ स्वसारः स्वसा स्वसारौ स्वसारः स्वसा स्वसारौ स्वसारः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः स्वसारं स्वसारौ स्वसृः स्वसारं स्वसारौ स्वसृः स्वसारं स्वसारौ स्वसृः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः स्वस्रा स्वसृभ्यां स्वसृभिः स्वस्रा स्वसृभ्यां स्वसृभिः स्वस्रा स्वसृभ्यां स्वसृभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः स्वस्रे स्वसृभ्यां स्वसृभ्यः स्वस्रे स्वसृभ्यां स्वसृभ्यः स्वस्रे स्वसृभ्यां स्वसृभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः स्वसुः स्वसृभ्यां स्वसृभ्यः स्वसुः स्वसृभ्यां स्वसृभ्यः स्वसुः स्वसृभ्यां स्वसृभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः
स्वसुः स्वस्रोः स्वसॄणां स्वसुः स्वस्रोः स्वसॄणां स्वसुः स्वस्रोः स्वसॄणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः स्वसरी स्वस्रोः स्वसृषु स्वसरी स्वस्रोः स्वसृषु स्वसरी स्वस्रोः स्वसृषु सम्बोधनप्रथमा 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 हे स्वसः हे स्वसारौ हे स्वसारः हे स्वसः हे स्वसारौ हे स्वसारः हे स्वसः हे स्वसारौ हे स्वसारः ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः माता मातरौ मातरः माता मातरौ मातरः माता मातरौ मातरः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः मातरं मातरौ मातृः मातरं मातरौ मातृः मातरं मातरौ मातृः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः मात्रा मातृभ्यां मातृभिः मात्रा मातृभ्यां मातृभिः मात्रा मातृभ्यां मातृभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः मात्रे मातृभ्यां मातृभ्यः मात्रे मातृभ्यां मातृभ्यः मात्रे मातृभ्यां मातृभ्यः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः मातुः मातृभ्यां मातृभ्यः मातुः मातृभ्यां मातृभ्यः मातुः मातृभ्यां मातृभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः मातुः मात्रोः मातॄणां मातुः मात्रोः मातॄणां मातुः मात्रोः मातॄणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः मातरि मात्रोः मातृषु मातरि मात्रोः मातृषु मातरि मात्रोः मातृषु सम्बोधनप्रथमा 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 हे मातः हे मातरौ हे मातरः हे मातः हे मातरौ हे मातरः हे मातः हे मातरौ हे मातरः ऐकारान्तः स्त्रीलिङ्गः रैशब्दः ऐकारान्तः स्त्रीलिङ्गः रैशब्दः ऐकारान्तः स्त्रीलिङ्गः रैशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः राः रायौ रायः
राहा रायौ रायः राहा रायौ रायः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः रायं रायौ रायः रायं रायौ रायः रायं रायौ रायः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः राया राभ्यां राभिः राया राभ्यां राभिः राया राभ्यां राभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः राये राभ्यां राभ्यः राये राभ्यां राभ्यः राये राभ्यां राभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः रायः राभ्यां राभ्यः रायः राभ्यां राभ्यः रायः राभ्यां राभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः रायः रायोः रायां रायः रायोः रायां रायः रायोः रायां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः रायी रायोः रासो रायी रायोः रासो रायी रायोः रासो संबोधन प्रथमा संबोधन प्रथमा संबोधन प्रथमा हे राहा हे रायौ हे रायः हे राहा हे रायौ हे रायः हे राहा हे रायौ हे रायः ओकारान्तः स्त्रीलिङ्गः गोशब्दः ओकारान्तः स्त्रीलिङ्गः गोशब्दः ओकारान्तः स्त्रीलिङ्गः गोशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः गौः गावौ गावः गौः गावौ गावः गौः गावौ गावः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः गां गावौ गाः गां गावौ गाः गां गावौ गाः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः गवा गोभ्यां गोभिः गवा गोभ्यां गोभिः गवा गोभ्यां गोभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः गवे गोभ्यां गोभ्यः गवे गोभ्यां गोभ्यः गवे गोभ्यां गोभ्यः पंचमी विभक्तिः पंचमी विभक्तिः पंचमी विभक्तिः गोः गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः
गोः गवोः गवां गोः गवोः गवां गोः गवोः गवां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः गवी गवोः गोषु गवी गवोः गोषु गवी गवोः गोषु संबोधनप्रथमा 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 हे गौः हे गावौ हे गावः हे गौः हे गावौ हे गावः हे गौः हे गावौ हे गावः औकारान्तः स्त्रीलिङ्गः नौशब्दः औकारान्तः स्त्रीलिङ्गः नौशब्दः औकारान्तः स्त्रीलिङ्गः नौशब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः प्रथमा विभक्तिः नौः नावौ नावः नौः नावौ नावः नौः नावौ नावः द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः नावं नावौ नावः नावं नावौ नावः नावं नावौ नावः तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः नावा नौभ्यां नौभिः नावा नौभ्यां नौभिः नावा नौभ्यां नौभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः नावे नौभ्यां नौभ्यः नावे नौभ्यां नौभ्यः नावे नौभ्यां नौभ्यः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः नावः नौभ्यां नौभ्यः नावः नौभ्यां नौभ्यः नावः नौभ्यां नौभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः नावः नावोः नावां नावः नावोः नावां नावः नावोः नावां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः नावी नावोः नौषु नावी नावोः नौषु नावी नावोः नौषु संबोधनप्रथमा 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 हे नौः हे नावौ हे नावः हे नौः हे नावौ हे नावः हे नौः हे नावौ हे नावः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे।